प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्यं आयुःकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं तृतीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंजमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं ततस्तमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि दृशन्त्यं यः पठे नरः दश विघ्नभयं तस्य सर्वसिद्धिकरं करप्रभुः विद्यार्थी लपते विद्यां धनार्थी लपते धनं पुत्रार्थी लपते पुत्रान् मोक्षार्थी लपते गतिं जपे गणपतिस्तोत्रं षट्पर्मासैफलं लपे संवत्सरेण सिद्धिं च लपते नार्थसञ्चयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पये तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः।